शियां कलशंस्पृष्ट्वा सहिता सविकलसाम्बुसमात्राय अत्र गायत्री सावित्री शान्ते पूजाय पूजार्थं दुर्दक्षैकार्कद्यव्याज नमस्कारः त्वयि प्राणः प्रतिष्ठितान् शिवः स्वर्गवासे विष्णुः आदित्या वसो रुद्रा विश्वे देवासवे त्वत्प्रसादादिनं कर्मं कर्तुं मे जलोद्भवाय शान्तित्यं कुरु मे देव प्रसन्नो भव सर्वदा प्रसन्नो भवाय अष्टेभ्यो ब्राह्मणेभ्यो विदित्वा समर्पयतस्य विद्या कोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। હું અહીંયા ઢાંક ગણપતિના મંદિરે આવી છું। આજે હું બહુ ખૂબ જ સત્કાર્ય એટલે કે ગણપતિ યજ્ઞ કરી રહી છું અને આ ઢાંકના ગણપતિ બધાની મનોકામના પૂર્ણ કરે છે અને મારી મનોકામના પૂર્ણ કરી એટલા માટે હું આજે ઢાંક ગણપતિના સ્થાને ગણપતિ યજ્ઞ કરવા આવી છું અને બધાને પણ કહું છું કે એકવાર ગણપતિના દર્શને આવો અને આપ પણ ગણપતિના મંદિરનો લાભ લો। गणपतये नमः। ओम बजरंगाय जय गणपतये ओम स्वाहाय ओम भूर्भुवः स्वाहाय ओम भुवः दष्टवो प्रणतिनां प्रशिरोदरांशाय वाग्वे प्रहदेव महर्षि पूज्या भक्त्यान् तस्मविदधातु शुभानिशा बृहस्पति प्रसुस्तानो मंच कुंहस बोलो श्री सिद्धि विनायक गणपति महादेव के बोलो श्री गणपति दादा ने बोलो श्री गणपति दादा ने अथ वसोद्धाराय ओम विश्वेश्वरीं जगद्धात्रीं देवी सम्मार्गाणि निद्रां भगवती विष्णुतां देश प्रभु ब्रह्मोवाच तम स्वाहा तम सदा तमेव सत्तानि देवता वातो देवता सूर्यो देवता रमा देवता वशवो देवता रुद्रा देवता